श्रीगुरुभ्यो नमः। हरिः ओं श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं लकारिण्यै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दं 2 अध्यायं 11 सर्पयागम्। ओं नमः चण्डिकायै सूतोवाच गतप्राणं तु राजानं बालं पुत्रं समीक्ष्य च चक्रुश्च मन्त्रिणः सर्वे परलोकस्य सत्क्रियाः गङ्गातीरे तद्ददेहं भस्मप्रायं महीपतिम् अकुरुभिश्चापि युक्तायां चिताया मध्यरे रोपयन् दुर्मरणे मृतस्यास्य चक्रुशैवौर्ध्वदैहिकम् क्रियां पुरोहितास्तस्य वेदमन्त्रैर्विधानतः तदुर्धानानि विप्रेभ्यो घास्वरसुवर्णं यथोचितम् अन्नं बहुविधं तत्र वस्त्राणि विविधानि च। मुहूर्ते स्वतं बालं प्रजानां प्रीतिवर्धनं सिंहासने शुभे तत्र मन्त्रिणः सन्निवेशयन् पौराजानपदालोकाः चक्रस्तं नृपतिं शुशं जनमेजय नामानां राजलक्षणसंयुतं दात्रेयी शिक्षयामास राजसिंहानि सर्वशः दिने दिने वर्धमानः स बभूव महामतिः प्राप्ते चैकादशे वर्षे तस्मै कुलपुरोहितः यथोचितं ददौ विद्यां जग्राह स यथोचितां धनुर्वेदं कृपपूर्णं तदा वस्मै सुसंस्कृतम् अर्जुनाय यथा द्रोणः कर्णाय भार्गवो यथा असम्प्राप्त विद्यो बलवान् बभूव दुरतिक्रमः। धर्मशास्त्रार्थकुशलः सत्यवादी जितेन्द्रियः चकार राज्यं धर्मात्मा पुरा धर्मसुतो यथा ततः सुवर्णवर्माख्यो राजा काशीपति किल वपुष्टमां शुभां कन्यां ददौ परीक्षिताय च सतां प्राप्यासितापाङ्गीं मुमुदे जनमेजयः काशीराजसुतां कान्तां प्राप्य राजा यथा पुरा विचित्रवीर्यो मुमुदे सुभद्रां च ययार्जुनः विजहार महीपालो वनेषु भवनेषु च तया कमलपत्राक्षा शच्या शतक्रतोर्यथा प्राजास्तस्य सुसन्तुष्टा बभूवुः सुकलालिताः मन्त्रिणः कर्मकुशलाः चक्रुकार्याणि सर्वशः एतस्मिन्नेव काले तक्षकेन परिक्लिष्टो हस्तिनापुरमभ्यगात् वैरस्यापचितिं गोस्य प्रकुर्यादिति चिन्तयन् परीक्षितसुतं मत्वा तं नृपं समुपागतः कार्याकार्यं न जानासि समये नृपसत्तम अकर्तव्यं करोष्यद्य कर्तव्यं न करोषि वै किं त्वां सम्प्रार्थयां यद्य गतामर्षं निरुद्यमम् अवैरज्ञं मतन्द्रज्ञं बालचेष्टासमन्वितं जनमेजय उवाच किं वैरं न मया ज्ञातं न किं प्रतिकृतं मया तद्वत् त्वं महाभाग करोमि यदनन्तरम् उत्तङ्ग उवाच पिता ते निहतो भूप तक्षकेण दुरात्मना मन्त्रिणस्त्वं समाहूय ऊचुस्ते द्विजशापेन दष्टसर्पेण वै मृतः जनमेजय उवाच शापोत्र कारणं राज्ञः शप्तस्य मुनिना किल तक्षकस्तु तुको दोषो ब्रूहि मे मुनिसत्तम उत्तङ्ग उवाच तक्षकेण धनं दत्त्वा कश्यपसन्निवारितः न स किं तक्षको वैरे पितृः तव भूपते भार्यारुरो पुरा भूप दष्टा सर्पेण सामृता अविवाहिता तु मुनिना जीविता च पुनः प्रिया रुरुणापि कृता तत्र प्रतिज्ञा चाति दारुणा यं यं सर्पं प्रपश्यामि तं तं हन्या आयुधेन वै एवं कृत्वा प्रतिज्ञां स शास्त्रपाणिरुरुस्तदा व्यचरत् पृथिवीं राज अपश्यद्दण्डमुद्यम्य हन्तुं तं समुपाययौ अभ्यहन् ऋषितो विप्रः तमुवाचातडुण्डुपः नापरोध्नोमि ते विप्र कस्मान् मामभिहंसि वै रुरुरुवाच प्राणप्रिया मे दयिता दट्टा सर्पेण सामृता प्रतिज्ञेयं तदा सर्पदुःखितेन मया कृता डुण्डुपौवाच नाहं दशामि तेन्ये वै ये दशन्ति भुजङ्गमाः शरीरसमयोगेन न मां हिंसि
भवितुमर्हसि उत्तङ्गवाच श्रुत्वा तां मानुषीं वाणीं सर्पेणोक्तां मनोहरां रुरुपप्रच्छ गोसि त्वं कस्माद्धुण्डपदं गतः सर्पवाच ब्राह्मणेऽहं पुरा भयं च प्रापितोत्यर्थम् अग्निहोत्रगृहे स्थितः तेन पीतेन सप्तोऽहं विह्वलेनातिवेपिना भवसर्पो मन्दबुद्धेयेनाहं दर्शितस्त्वया मया प्रसादितोत्यर्थं सर्पेणासौ द्विजोत्तमः मामुवाचात तत्क्रोधात् किञ्चिच्चान्तिमवाप्य च रुरुस्ते मोचिता शापः यास्य सर्पं भविष्यति प्रमतेस्तु सुतो नूनम् इति मां सोऽब्रवीत् वचः सोऽहं सर्पो रुरुस्त्वं शृणु मे परमं वचः अहिंसा परमो धर्मो विप्राणां नात्र संशयः दया सर्वत्र कर्तव्या ब्राह्मणेन विजानता यज्ञादन् यत्र विप्रेन्द्र न हिंसा याज्ञिकी मता कृत्वा तस्य च शापान्तं परित्यक्तं च हिंसनं विवाहिता तेन बाला मृता सञ्जीविता पुनः कदनं सर्वसर्पाणां कृतं वैरमनुस्मरन् त्वं तु वैरं समुत्सृज्य वर्तसे पन्नकेष्वत विमन्युर्भरतश्रेष्ठपितृघातकरेषु वै अन्तरिक्षे मृतस्तातः स्नानदानविवर्जितः तस्योद्धारं च राजेन्द्र कुरु हत्वा पन्नगान् पितुर्वैरं न जानाति जीवन्नेव मृतो हि सः दुर्गतिस्ते पितुस्तावद्यावत्तान्न हनिष्यसि अम्बामकमिषं कृत्वा गुरु यज्ञं नृपोत्तमः सर्पसत्रं महाराज पितुर्वैरं नेत्राभ्यामाश्रुपातं च चकारातीव दुःखितः तिङ्मामस्तु सुदुर्बुद्धेः वृतामानकरस्य वै पिता यस्य गतिं घोरं प्राप्तः पन्नगपीडितः अद्याहम् अकमारभ्य करोम्यपचितिं पितुः हत्वा सर्पानसन्दिग्धो दीप्यमाने विभावसो आहूय मन्त्रिणः सर्वान् राजावचनमब्रवीत् कुर्वन्तु यज्ञसंभारं यथार्हं मन्त्रिसत्तमाः गङ्गातीरे शुभाम्बो मे मापयित्वा द्विजोत्तमैः कुर्वन्तु मण्डपं स्वस्थाः शतस्तम्भं मनोहरं वेदी यज्ञस्य कर्तव्या ममाद्य सचिवा खलु तदङ्गद्वे विधेयो वै सर्पसत्र सुविस्तरः तच्च शीघ्रमाहूयतां विप्राः सर्वज्ञा वेदपारगाः सूत उवाच मन्त्रिणस्तु तदा चक्रो भूपवाक्यै विचक्षणाः यज्ञस्य सर्वसंभारं वेदीं यज्ञस्य विस्तृतां हवने वर्तमाने तु सर्पाणां तक्षको गतः इन्द्रं प्रतिभयार्तोऽहं त्राहि मामिति चाब्रवीत् भयभीतं समाश्वास्य श्वासने सन्निवेश्य च दधाव भयमत्यर्थं निर्भयो भव पन्नगः तमिन्द्र शरणं ज्ञात्वा मुनिर्दत्ता भयं तथा उत्तङ्गो ह्यवदुद्विग्नः सेन्द्रं कृत्वा निमन्त्रणं स्मृतस्तदा तक्षकेण यायावरकुलो राजा तमर्चयामास दृष्ट्वा बालं सुपण्डितम् अर्चयित्वा नृपस्तं तु छन्दयामास वाञ्छितैः स तु वव्रे महाभागयज्ञोऽयं विरमत्विति सत्यबद्धो नृपस्तेन प्रार्थितश्च पुनस्तथा होमं निवर्तयामास सर्पाणां मुनिवाक्यतः भारतं श्रावयामास वैशम्पायनविस्तरात् श्रुत्वापि नृपतिकामं न शान्तिमभिजग्मिवान् व्यासं पप्रच भूपालो मम शान्तिः कथं भवेत् मनोहितज्ञते कामं किं करोमि वदस्व मे पिता मे दुर्भगस्यैव मृतः पार्थसुतात्मजः
क्षत्रियाणां महाभागसङ्ग्रामे मरणं वरं रणे वा मरणं व्यास गृहे वा विधिपूर्वकं मरणं न पितुर्मे भूत् अन्तरिक्षे मृतो वशः शान्त्युपायं वदस्त्वात्र त्वं च सत्यवती सुत यथा स्वर्गं व्रजेदाशु पिता मे दुर्गतिं गतः इति श्रीमद्देवी भागवत महापुराणे अष्टादशसाहस्र्यां संहितायां द्वितीयस्कन्धे सर्पसत्रवर्णनं नाम एकादशोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।